श्रीमानसतीर्थस्तुतिः। मानससरोवर तीर्थं सुमानसं वन्दे कैलासगिरिसंस्थितं संसारतापशमनं परमानन्ददायकं श्रीतीर्थं मानसं वन्दे शिवाभ्यां नित्यसंस्थितं निर्मलं नित्यसंसेव्यं सच्चिदानन्दलक्षणं गङ्गादिसर्वतीर्थेभ्यः पवित्रं पापनाशनं ब्रह्मादिसुरसंसेव्यं शिवानुग्रहकारणं ज्ञानरूपं ज्ञानगम्यं सत्यशान्तिप्रदं निरुणां नित्यशुद्धं शिवाकारं वन्दे श्रीमानसं सरः। मोक्षश्रीलसितं नित्यं शिवज्ञानप्रदायकं विश्वेश्वरवरालभ्यं वन्देऽहं मानसाह्वयम्। श्रीमन्मानसतीर्थराजमनिशं कैलासशैलस्थितं नित्यं भूतपतेस्तथैव गिरिजास्नानैकपूतं शिवं ये नित्यं हृदि संस्मरन्ति मनुजाः मोक्षैकसंवादकाः। तस्मात् नित्यमनुस्मरन्तु सुजनाः तीर्थं परं मानसं संवेद्यं निगमागमादिविनुतं कैवल्यसम्पादकं नानायो हि मुनीन्द्रचारणगणैः सिद्धैः सुरैः सेवितं संसेव्यं सकलैर्जनैर्भुवि मुदा संसारतापापहं विख्यातं विजयप्रदं भुवि निरुणां सन्दर्शनात् मोक्षदं नित्यानन्दरसालयं निरुपमं सद्भक्तकल्पद्रुमं नानासारसुसारभूतममलं त्रैलोक्यसंरक्षकं विख्यातं विजयप्रदं विधिनुतं विश्वेशसम्पालितं विश्वज्ञातविभूतिभाषितपदं विश्वैकशान्तिप्रदं शैवाद्वैतसुसिद्धिदं शिवपरं श्रीमानसं नौम्यहं नानाकारणकारणं नतजनश्रेयैकसम्पत्प्रदं विश्वोत्पत्तिविनाशरक्षणचनं विश्वैकसम्मोहनं श्रीमन्निर्मलरामनाथ विदुषा सङ्कीर्तितं सर्वदा। श्रीमत्पावनपावनं श्रुतिशिरोवेद्यं शिवज्ञानदं श्रीमन्नन्दी शिवैकपार्षदनुतं पीयूषसारोपमं सर्वज्ञादि सुलक्षणैकनिलयं नित्यैकभूयोत्सवं श्रीमन्मानसतीर्थराजममलं भूत्यै भुवः सर्वदा। इति गुरुमूर्ति शिवयोगी श्रीनिर्मलरामनाथ शर्मकृत श्रीमानसतीर्थस्तुतिः।